तथा मया यत्नः क्रियते इति तैः उक्तं तेषां पथि अहमपि चलन् किञ्चित् केचन विषयाः प्रस्तूयन्ते तस्मिन् लक्षणे। साध्य संशयजनक कोटिद्वयोपस्थापक पक्षधर्मता ज्ञान विषयत्वे सति हेत्वभिमतः सः इति चिन्तामणिकाराणां सव्यविचार लक्षणं संशयजनकताघटितं लक्षणमस्ति। दीधिकाराणां व्याख्याग्रन्थः एवमस्ति। कोटिद्वयोपस्थापकं सत् साध्यसन्देहजनकं साध्यसंशयजनक कोटिद्वयोपस्थितिजनकमिति यावदु इति दीधिकाराणां ग्रन्थः अस्ति। अत्र किञ्चित् मूलकारोक्तलक्षणस्य किञ्चित् विलक्षणतया दीधिकाराणां व्याख्या भाति। कुतः इत्युक्तौ यथाश्रुतमूलग्रन्थे साध्यसंशयजनक कोटिद्वयोपस्थापक पक्षधर्मता ज्ञान विषयत्वे सति इत्यस्ति। संदेहजनकेति साध्यसंदेहजनकत्वं कुत्र अन्वितं भवति? साध्यसंदेहजनक कोटिद्वयोपस्थापक इत्यस्ति। कोटिद्वयोपस्थापक इत्यस्य कोटिद्वयोपस्थितिजनक इति। इदं साध्यसन्देहजनकत्वं पक्षधर्मताज्ञाने अन्वितं भवति। एकदेशे कोटिद्वयोपस्थितौ कथम् अन्वितं भवति? अतः मूलग्रन्थेन पक्षधर्मताज्ञाने साध्यसन्देहजनकत्वं कोटिद्वयोपस्थितिजनकत्वं च लभ्यते। परन्तु सिद्धान्ते अस्य लक्षणस्य व्याख्या साध्यसन्देहजनिका या कोटिद्वयोपस्थितिः तज्जनकं यत् पक्षधर्मताज्ञानं तद्विषयत्वम् अथवा तदीय विशेष्यतानिरूपित प्रकारतावच्छेदकता पर्याप्त्यधिकरण धर्मवत्वम् इति परिष्कारः अस्ति। अत्रैव क्लेशः। एतादृशः अर्थः अर्थलाभाय दीधिकारैः कोटिद्वयोपस्थापकं सत् साध्यसन्देहजनकम् इति व्याख्या कृता। कथमयमर्थः लभ्यते इति अनन्तरं क्रमेण अहं वदामि। समयः द्रष्टव्यः। प्रथमतः लक्षणमुक्त्वा लक्षणसमन्वयं करोमि, अनन्तरं केचन विशेषाः प्रस्तूयन्ते। सिद्धान्तरीत्या एवं लक्षणमस्ति। साध्यसन्देहजनिका या कोटिद्वयोपस्थितिः तज्जनकं यत् पक्षधर्मताज्ञानं तद्विषयत्वं। सामान्यतः इदमेव लक्षणं। सव्यभिचारे लक्षणसमन्वयः कर्तव्यः। सव्यभिचारो नाम साधारणम् असाधारणम् अनुपसंहारि च त्रिष्वपि लक्षणसमन्वयः कर्तव्यः। प्रथमतः साधारणे हेतौ लक्षणसमन्वयः क्रियते। उदाहरणं पर्वतो धूमवान् वह्नेः इति व्यभिचारिस्थलं साधारणहेतुः, वह्निः साधारणहेतुः, तत्र लक्षणसमन्वयः क्रियते। साध्यसन्देहः इत्युक्तौ पर्वतो धूमवान् न वा
इत्याकारकः साध्यसन्देहः तज्जनिका या कोटिद्वयोपस्थितिः धूमधूमाभाव उपस्थितिः तज्जनकं यत् पक्षधर्मता ज्ञानं धूमधूमाभावसहचरित वह्निमान् पर्वतः इत्याकारकं पक्षधर्मता ज्ञानं तद्विषयत्वं वह्नौ वर्तते इति कृत्वा साधारणे लक्षणसमन्वयः जातः। अनेन पक्षधर्मता ज्ञानेन धूमधूमाभावसहचरित वह्निमान् पर्वतः इत्याकारक पक्षधर्मता ज्ञानेन धूमधूमाभाव उपस्थितिद्वयं कथं जातम् इति किञ्चित् विव्रियते। सम्बन्धिप्रकारकं ज्ञानं सम्बन्ध्यन्तरस्मारकम् इति नियमः अस्ति। इदं ज्ञानं धूमधूमाभावसहचरित वह्निमान् पर्वतः इति ज्ञानं सम्बन्धिप्रकारकं ज्ञानं। कथं धूमधूमाभावसहचरितत्वं सम्बन्धः सामानाधिकरण्यं धूमधूमाभावसामानाधिकरण्यं सम्बन्धः तादृशसम्बन्धविशिष्टः वह्निः तादृशसम्बन्धि वह्निप्रकारकं ज्ञानम् इदं वह्निमान् पर्वतः इति किल उच्यते। अतः धूमधूमाभावसहचरित वह्निमान् पर्वतः इति ज्ञानं सम्बन्धिप्रकारकं ज्ञानं जातम्। अनेन ज्ञानेन सम्बन्ध्यन्तर स्मरणं जायते। सम्बन्धी अन्यः इत्युक्तौ धूमः धूमाभावश्च तादृश धूमधूमाभावयोः स्मरणं जायते। तदेव स्मरणमेव उपस्थितिः। एवञ्च अनेन किं धूमधूमाभावसहचरित वह्निमान् पर्वतः इत्याकारक सम्बन्धिप्रकारकज्ञानेन सम्बन्ध्यन्तरस्मरणं जातमिति कृत्वा धूमधूमाभाव उभय उपस्थितिः जाता। तादृश उपस्थितिद्वयेन पर्वतो धूमान् न वा इति संशयः जातः। एवञ्च साध्यसंशयजनिका इयम् उपस्थितिः तादृश उपस्थितिजनकं पक्षधर्मताज्ञानं तद्विषयत्वं वह्नौ वर्तते। अथवा तादृशनिश्चयीय निश्चयीय प्रकारतावच्छेदकता पर्याप्त्यधिकरण धर्मः इत्युक्तौ धूमधूमाभावसहचरितत्वं वह्नित्वञ्च इदम् उभयं वह्नौ वर्तते इति कृत्वा लक्षणसमन्वयः जातः। असाधारणे पर्वतो वह्निमान् गगनात् इत्यत्र वह्न्यभाववद्व्यावृत्त गगनवान् पर्वतः इत्याकारकं पक्षधर्मताज्ञानं तेन पक्षधर्मताज्ञानेन वह्न्यभाव उपस्थितिद्वयं जातं पूर्वदेव। तादृश उपस्थितिद्वयेन पर्वतो वह्निमान् न वा इत्याकारक संशयः जातः। व्यावृत्तत्वं वह्न्यभाववद्व्यावृत्त वह्न्यभाववद्व्यावृत्त गगनवान् पर्वतः इति पक्षधर्मताज्ञानं। साध्यसंशयः पर्वतो वह्निमान् न वा इति पक्षवृत्तित्वज्ञानं। पक्षधर्मताज्ञानं नाम पक्षवृत्तित्वज्ञानं। तत्र धूमधूमाभावसहचरित वह्निमान् पर्वतः इति किल अन्ततः उच्यते। धूमधूमाभावसहचरित वह्निः हेतुः पक्षधर्मताज्ञानं नाम हेतोः पक्षवृत्तित्वज्ञानमेव किल। अधिकं प्रवेशः भवतु अधिकप्रवेशे हानिस्तु न जाता किल। हानिस्तु न जाता। वह्निमान् पर्वतः इति धूमान् पर्वतः इति पक्षधर्मताज्ञानं न वा इति तादृशमेव किञ्चित् अधिकं जातं। न्यूनं जातं चेत् क्लेशः। अधिकं जातं चेत् बहु क्लेशः नास्ति इति कथञ्चित् वक्तुं शक्यते। विशिष्टं शुद्धः नातिरिच्यते इति वा कथञ्चित् वक्तुं शक्यते। तत्र क्लेशः नास्ति। एवञ्च साध्यसन्देहः इत्युक्तौ पर्वतो अत्र पर्वतो वह्निमान् न वा इति साध्यसंशयसन्देहः
साध्यसन्देहजनिका या कोटिद्वयोपस्थितिः वन्यवन्यभावोपस्थितिः तज्जनकं यत् पक्षधर्मताज्ञानं वन्यवन्यभाववद्व्यावृत्त गगनवान् पर्वतः इत्याकारकं पक्षधर्मताज्ञानं तादृशज्ञानीयप्रकारतावच्छेदकता पर्याप्त्यधिकरणं धर्मः इत्युक्तौ वन्यवन्यभावव्यावृत्तत्वम् एवं किं गगनत्वञ्च धर्मद्वयं गगनरूपहेतौ वर्तते इति कृत्वा लक्षणसमन्वयः यदि निश्चितसाध्यतदभाववद्व्यावृत्तत्वम् असाधारण्यम् इत्युच्यते चेत् इदमपि उदाहरणं भवति पर्वतोऽन्यमान् गगनादित्यपि उदाहरणं भवति एवं शब्दः अनित्यः शब्दत्वादित्यपि उदाहरणं भवति अतः शब्दे यदा अनित्यत्वनिश्चयः संशयः अस्ति शब्दे अनित्यत्वसंशयः अस्ति तदानीं निश्चितसाध्यवान् निश्चित अनित्यत्ववान् घटादिः एवं निश्चित अनित्यत्वाभाववान् गगनादिः एवञ्च निश्चितसाध्यवद्व्यावृत्तत्वमप्यस्ति शब्दत्वे निश्चितसाध्याभावव्यावृत्तत्वमप्यस्ति शब्दत्वे एवञ्च अत्रापि साध्यसंशयः इत्युक्तौ शब्दः अनित्यो न वा इत्याकारक साध्यसंशयः साध्यसंशयजनिकाया कोटिद्वयोपस्थितिः शब्दः अनित्यत्वतदभावविषयक उपस्थितिः तादृश उपस्थितिद्वयजनकं यत् पक्षधर्मताज्ञानं अनित्यत्वतदभाववद्व्यावृत्त शब्दत्ववान् शब्दः इत्याकारकं पक्षधर्मताज्ञानं तादृशज्ञानीयप्रकारतावच्छेदकतापर्याप्त्यधिकरणधर्मः इत्युक्तौ अनित्यत्वतदभाववत् अनित्यः निश्चितानित्यत्वतदभाववद्व्यावृत्तत्वं शब्दत्वत्वञ्च तादृशधर्मद्वयं शब्दत्वरूपहेतौ वर्तते इति कृत्वा तत्रापि लक्षणसमन्वयः एवम् अनुपसंहारिणी सर्वमनित्यं मेयत्वात् इत्यत्र तत्रापि पक्षधर्मताज्ञानम् अनित्यत्वतदभावसहचरितमेयत्ववत् सर्वम् इत्याकारकं पक्षधर्मताज्ञानम् तज्जन्या कोटिद्वयोपस्थितिः इत्युक्तौ अनित्यत्वतदभावविषयकोपस्थितिः तज्जन्यः संशयः इत्युक्तौ सर्वमनित्यं न वा इति संशयः इति एवं क्रमेण लक्षणसमन्वयः भवति परन्तु यदा सर्वस्मिन् अनित्यत्वसंशयः अस्ति तदानीं किं धर्तुं शक्यते अनित्यत्वतदभाववत्पदेन अनित्यत्ववत्पदेन अनित्यत्वाभाववत्पदेन किं धर्तुं शक्यते इत्युक्तौ तत्र कथं समन्वयः कर्तव्यः यदा यस्मिन् काले कस्मिंश्चित् पदार्थे अनित्यत्वनिश्चयः अनित्यत्वाभावनिश्चयश्च अस्ति यस्मिन् काले अनित्यत्वनिश्चयः अस्ति अनित्यत्वाभावनिश्चयोऽप्यस्ति तदानीन्तन अनित्यत्वतदभावसहचरितत्वं मेयत्वे वर्तते तादृश अनित्यत्वतदभावसहचरितमेयत्ववत् सर्वम् इत्याकारकं पक्षधर्मताज्ञानमादाय संशयः इत्युक्तौ सर्वमनित्यं न वा इत्याकारकसंशयः सादृशसंशयजनिका कोटिद्वयोपस्थितिः अनित्यत्वतदभावविषयकोपस्थितिः तज्जनकं पक्षधर्मताज्ञानम् अनित्यत्वतदभावसहचरितमेयत्ववत् सर्वम् इत्याकारकं पक्षधर्मताज्ञानं तद्विषयत्वं मेयत्वे अथवा तज्ज्ञानीयप्रकारतावच्छेदकता पर्याप्त्यधिकरणधर्मः इत्युक्तौ अनित्यत्वतदभावसहचरितत्वं मेयत्वत्वञ्च तदुभयं मेयत्वरूपहेतौ वर्तते इति कृत्वा लक्षणसमन्वयः भवति वस्तुतः एवमेव वक्तव्यं भवति तत्र किं प्रकारतायां तादृशनिश्चयीय तादृशज्ञानीय प्रकारतावच्छेदकता पर्याप्त्यधिकरणधर्मवत्वम् इत्युच्यते किल ज्ञानीयप्रकारतायां ज्ञाननिरूपितत्वम् उपलक्षणविधये एव प्रवेष्टव्यम् अस्ति वस्तुतः एवमेव प्रवेष्टव्यम् अन्यथा नित्यदोषे साधारणे अव्याप्तिः स्यात् यदा धूमधूमाभावसहचरित वन्यमान् पर्वतः इत्याकारकज्ञानं नास्ति तदानीमेव अयं दोषः साधारणं दोषः नित्यदोषः अयम् अतः ज्ञाननिरूपितत्वं
उपलक्षणविधया एव प्रवेष्टव्यमस्ति प्रकारतायाम्। अतः प्रकारतावच्छेदकता पर्याप्त्यधिकरणधर्मवत्वम् अत्र तदानीन्तना इति तालं स्वीकृत्य वक्तुं शक्यते इति ग्रन्थकारैः समाहितं वर्तते। तावत्पर्यन्तं लक्षणसमन्वयादिकं जातम्। इदानीं वस्तुतः मूलग्रन्थेन साध्यसन्देहजनक कोटिद्वयोपस्थापक पक्षधर्मताज्ञानविषयत्वे सति हेत्वभिमतः सः इति मूलकारोक्तं लक्षणम्। यथाश्रुतलक्षणं स्वीक्रियते चेत् पक्षधर्मताज्ञाने साध्यसन्देहजनकत्वं कोटिद्वयोपस्थितिजनकत्वं च लभ्यते। यदि एवमेव लक्षणम् उच्यते चेत् तर्हि अयं नित्यो ज्ञानात् इत्यत्र दीधितिकारैः अग्रे जनकान्तपदसार्थक्यम् उच्यते। जनकान्तपदप्रवेशेन अयं नित्यो ज्ञानात् सद्धेतौ नित्यत्वव्याप्ये ज्ञाने सद्धेतौ नातिव्याप्तिः जनकान्तदानेन इति दीधितिकारैः अग्रे उच्यते। यदि जनकान्तपद यदि साध्यसन्देहजनकत्वं कोटिद्वयोपस्थितिजनकत्वं च पक्षधर्मताज्ञाने एव यदि निवेश्यते तर्हि जनकान्तपदनिवेशेपि अतिव्याप्तिवारणं नैव भवति। कुतः इत्युक्तौ तत्र पक्षधर्मताज्ञानमित्युक्तौ एवं स्वीक्रियते नित्यत्व तदभावविषयक ज्ञानवानयम् आत्मा इति पक्षधर्मताज्ञानं स्वीक्रियते। इदं नित्यत्व तदभावयोः विषयित्वं सम्बन्धः विषयित्वं ज्ञाने अस्ति। सम्बन्धिप्रकारकं ज्ञानम् इदं जातम्। सम्बन्धिप्रकारकं ज्ञानं सम्बन्ध्यन्तरस्मारकम् इति कृत्वा इदं ज्ञानं नित्यत्वतदभावयोः उपस्थितिजनकं जातं, सम्बन्ध्यन्तरस्मारकं जातम्। अतः एकं दलम् आगतं, कोटिद्वयोपस्थितिजनकत्वम् अस्मिन् पक्षधर्मताज्ञाने आगतं, साध्यसन्देहजनकत्वमपि आगतम्। कथं साध्यसन्देहजनकत्वं कथमिति शङ्का उदेति। कुतः इत्युक्तौ कीदृशं ज्ञानं साध्यसन्देहजनकं भवति इत्युक्तौ साधारणधर्मवद्धर्मिज्ञानम् असाधारणधर्मवद्धर्मिज्ञानम् इदमेव भवति। तदेव विप्रतिपत्तिवाक्यजन्यं तदेव किं साध्यसन्देहजनकं भवति। इदं तु साधारणधर्मवद्धर्मिज्ञानं नास्ति, असाधारणधर्मवद्धर्मिज्ञानं नास्ति, विप्रतिपत्तिवाक्यजन्यं ज्ञानमपि नास्ति। तर्हि कथं साध्यसंशयजनकमिति संशयः आगच्छति। परन्तु धर्मितावच्छेदकप्रकारकज्ञानमुद्रया इदं ज्ञानं नाम नित्यत्वतदभावविषयकज्ञानवानयम् इति ज्ञानं साध्यसंशयजनकं भवति। कथम् इत्युक्तौ साध्यसंशयः इत्युक्तौ नित्यत्वतदभावविषयकज्ञानवानयं नित्यो न वा इत्याकारकः साध्यसंशयः। अस्मिन् ज्ञाने धर्मितावच्छेदकं नित्यत्वतदभावविषयकज्ञानं धर्मितावच्छेदकम् इदं त्वञ्च धर्मितावच्छेदकं। यतः नित्यत्वतदभावविषयकज्ञानवानयं नित्यो न वा इति ज्ञानं स्वीकृत्य नित्यत्वतदभावविषयकज्ञानम् इदं त्वं द्वयमपि धर्मितावच्छेदकमस्ति। एतादृशधर्मितावच्छेदकप्रकारकं ज्ञानं इदानीं स्वीकृतं पक्षधर्मताज्ञानं नित्यत्वतदभावविषयकज्ञानवानयम् आत्मा इत्याकारकं पक्षधर्मताज्ञानं च। यतः तस्मिन् ज्ञाने नित्यत्वतदभावविषयकज्ञानं प्रकारः इदं त्वञ्च प्रकारः। एवञ्च धर्मितावच्छेदकप्रकारकज्ञानमुद्रया इदं ज्ञानं नित्यत्वतदभावविषयकज्ञानवानयम् आत्मा इति पक्षधर्मताज्ञानं साध्यसन्देहजनकं जातम्। अयं नित्यो न वा इत्याकारकसाध्यसन्देहजनकं जातम्। एवं कोटिद्वयोपस्थितिजनकं च जातम्। एवञ्च साध्यसन्देहजनकं
कोटिद्वयो इदानीम् अत्रापि भवद्भिरुक्त यतः प्राक् यत् पृष्टं तथा अयं साध्यसंशयो वा इति अयं नित्यो न वा इति साध्यसंशयः परन्तु इदानीं संशयस्य आकारः कः नित्यत्वतद्भावविषयकज्ञानानयम् आत्मा नित्यो न वा इति भवति अयमपि यतः सामानाधिकरण्येन अवगाहमानः साध्यसंशयः इति पक्षतावच्छेदकसामानाधिकरण्येन भवतु अयमपि साध्यसंशय एव एवञ्च धर्मितावच्छेदकप्रकारकज्ञानमुद्रया इदं ज्ञानं नित्यत्वतद्भावविषयकज्ञानवानयमात्मा इति ज्ञानं किं साध्यसन्देहजनकं जातं कोटिद्वयोपस्थितिजनकञ्च जातमिति कृत्वा एतादृशज्ञानमादाय ఏమయ్యా జ్ఞానరూప జ్ఞానీయ ప్రకారతావచ్ఛేదకత పర్యాప్త్యధికరణ ధర్మ ఇత్యుక్తో నిత్యత్వ తదభావ విషయకత్వం జ్ఞానత్వంచ ఏతదుభయం జ్ఞానరూపహేతో వర్తతే కృత్వా జ్ఞానే అతివ్యాప్తిः సద్హేతౌ జ్ఞానే అతివ్యాప్తిः తదवस्थेऽस्ति धीतिकारैः जनकान्तपदसार्थक्यकथनम् असङ्गतं स्यात् अतः एवं तादृशसार्थक्यप्रदर्शनेन साध्यसन्देहजनकत्वं पक्षधर्मताज्ञाने नास्ति साध्यसन्देहजनकत्वम् उपस्थितिजनकत्वं च पक्षधर्मताज्ञाने इति अवश्यं वक्तव्यमिति दीतिकारैः एवं लक्षणं सिद्धान्ते साध्यसन्देहजनककोटिद्वयोपस्थितिजनकपक्षधर्मताज्ञानविषयत्वम् इति चिन्तामणिकाराणां यद् लक्षणमस्ति तस्य एवं विवरणं कृतमस्ति अत्र दीधितिकारैः किं दीधितिकारैः किं सार्धक्यद्वयं प्रदर्शितं साध्यसन्देह अयं दोषः कथं वार्यते साध्यसन्देहजनिकाया कोटिद्वयोपस्थितिः तज्जनकं यत् पक्षधर्मताज्ञानम् इति इदानीं एतत् ज्ञानं साध्यसंशयजनकमिति नास्ति इदानीं ज्ञानजन्या कोटिद्वयोपस्थितिः साध्यसन्देहजनिका इत्यस्ति एतादृशज्ञानजन्यकोटिद्वयोपस्थितिस्तु साध्यसन्देहजनिका नास्ति कीदृशकोटिद्वयोपस्थितिः इतः प्राक् अस्माभिः यदुक्तं साधारणधर्मवद्धर्म्यज्ञानजन्यकोटिद्वयोपस्थितिः असाधारणधर्मवद्धर्म्यज्ञानजन्यकोटिद्वयोपस्थितिः विप्रतिपत्त्यवाक्यजन्यकोटिद्वयोपस्थितिरेव साध्यसंशयजनिका इयम् उपस्थितिः तादृशी नास्ति यतः इदं नित्यत्वतद्भावविषयकज्ञानवानयम् इति ज्ञानं साधारणधर्मवद्धर्म्यज्ञानं नास्ति एवम् असाधारणधर्मवद्धर्म्यज्ञानं नास्ति विप्रतिपत्तिवाक्यजन्यं ज्ञानमपि नास्ति अतः एतादृशवाक्यजन्यकोटिद्वयोपस्थितिः साध्यसंशयजनिका न भवति इति कृत्वा सिद्धान्ते विधिकारोक्तपरिष्कारे अतिव्याप्तिः वार्यते अतः अवश्यम् अस्य लक्षणस्य एवं परिष्कारः कर्तव्यः अस्ति वस्तुतः चिन्तामणिकारोक्तग्रन्थपरिशीलनेन साध्यसन्देहजनकत्वं कोटिद्वयोपस्थापकत्वं च पक्षधर्मताज्ञाने भाति परन्तु तथा नास्ति इदानीं जनकान्तपद अनिवेशे साध्य दीर्घकारोक्तलक्षणे साध्यसन्देहजनककोटिद्वयोपस्थापकपक्षधर्मताज्ञानविषयत्वम् इत्यस्ति किल जनकान्तपदानिवेशे किं भवति कोटिद्वयोपस्थापकपक्षधर्मताज्ञानविषयत्वम् इत्यस्ति एतावन्मात्रम् उच्यते चेत् इदानीं यदुक्तं तत्रैव तत्र भवति वा अयं नित्यो ज्ञानादि तत्र भवति यतः पक्षधर्मताज्ञानम् इत्युक्तौ नित्यत्वतद्भावविषयकज्ञानवानयम् आत्मा इति पक्षधर्मताज्ञानं तेन कोटिद्वयोपस्थितिः जायते एव यतः सम्बन्धिप्रकारकं ज्ञानम् इदम् इति कृत्वा सम्बन्ध्यन्तरस्मारकं भवति नित्यत्वतद्भावविषयक उपस्थितिजनकं भवति इति कृत्वा इदं ज्ञानं कोटिद्वयोपस्थापकं यत् पक्षधर्मताज्ञानं नित्यत्वतद्भावविषयकज्ञानवानयमात्मा इति ज्ञानं तद्विषयत्वं ज्ञाने हेतुः वर्तते इति कृत्वा तत्र अतिव्याप्तिः अतः साध्यसन्देहजनकत्वं दलं निविष्टः साध्यसन्देहजनकत्वम् उपस्थितो यदा इदमेव न अन्योपि दोषः अस्ति कुत्र अस्ति वन्यमान् धूमादित्यत्रैव पर्वतो वन्यमान् धूमादित्यत्रैव धूमरूपसद्धेतौ अतिव्याप्तिः तत्रापि अतिव्याप्तिः कथम् इत्युक्तौ
तत्र पक्षधर्मताज्ञानं कीदृशं गृह्यते वन्यसहचरित वन्यभाववत् व्यावृत्त धूमवान् पर्वतः इत्याकारकं ज्ञानं स्वीक्रियते। तेन ज्ञानेन कोटिद्वयोपस्थितिः जाता। अतः कोटिद्वयोपस्थापकं यत् पक्षधर्मताज्ञानम् इत्युक्तौ वन्यसहचरित वन्यभाववत् व्यावृत्त धूमवान् पर्वतः इत्याकारकं ज्ञानं तद्विषयत्वमादाय धूमे अतिव्याप्तिः। एवं यदा यदा यथा अयं नित्यो ज्ञानादित्यत्र ज्ञानरूपसत्येतौ अतिव्याप्तिः एवं पर्वतोऽन्यमान् धूमादित्यत्रापि धूमरूपसत्येतौ अतिव्याप्तिः। अतः साध्यसन्देहजनकेति जनकान्तदलम् आवश्यकं। तन्निवेशे च एतादृशज्ञानजन्या उपस्थितिः साध्यसन्देह नित्यत्व तदभावविषयकज्ञानवानयमात्मा इति पक्षधर्मताज्ञानजन्या उपस्थितिः साध्यसन्देहजनिका न भवति। अतः इदं ज्ञानं साधारणादिधर्मवद्धर्मिज्ञानं नास्ति। एवं किं वन्यसहचरित वन्यभावव्यावृत्त धूमान् पर्वतः इति ज्ञानमपि साधारणादिधर्मवद्धर्मिज्ञानं नास्ति कृत्वा तज्जन्या उपस्थितिः साध्यसन्देहजनिका न भवति इति कृत्वा तत्रापि अतिव्याप्तिः वार्यते। अतः जनकान्तदलसार्थक्यम् इदम्। अन्यत् सार्थक्यम् उच्यते। कोटिद्वयोपस्थापकेति पदानिवेशे लक्षणं किं भवति? साध्यसन्देहजनक पक्षधर्मताज्ञानविषयत्वम् इति लक्षणं भवति। तदानीं परतो वन्यमान् धूमादित्यादौ पुरोवर्ति पर्वतो वन्यमान् धूमात् पुरोवर्ति पर्वतो वन्यमान् धूमादित्यादौ पुरोवर्तितावान् पर्वतः इत्याकारकं पक्षधर्मताज्ञानमादाय पुरोवर्तित्वे अतिव्याप्तिः। इदं पुरोवर्तित्वं वन्यव्याप्यम् इति चेत् सद्धेतुः तत्र अतिव्याप्तिः। यदि पर्वतनिष्ठं चेत् सद्धेतुः व्याप्यं भवति, वन्यव्याप्यं भवति। ह्रदादिनिष्ठं चेत् विरुद्धं भवति। साध्य असामानाधिकरण्यात् वन्य असामानाधिकरण्यात् इदं ह्रदनिष्ठं पुरोवर्तित्वं वन्यविरुद्धं भवति। यत्किमपि भवतु अलक्ष्यमेव। सद्धेतुश्चेत् सर्वथा अलक्ष्यं। हेत्वाभासः विरुद्धः ग्रन्थे व्याप्ये पुरोवर्तित्वे व्याप्ये विरुद्धे च अतिव्याप्तिः। पुरोवर्तित्वे एव पुरोवर्तित्वं किन्निष्ठं ग्राह्यं? हृदः पक्षः भवति। परन्तु केवलं पर्वतं स्वीकृत्य पर्वतस्य प्रवर्तित्वं वा हृदस्य प्रवर्तित्वं वा एवं भाति। नाम पुरोवर्ति पर्वतो वन्यमान् धूमात् इत्यत्रैव नाम तदपि चिन्तितं तदैव वक्तव्यं वा आवश्यकं वा इति चिन्त्यते। तत्र पुरोवर्तित्वे अतिव्याप्तिः। पुरोवर्तिपर्वतः इत्युक्तौ पुरोवर्तित्वं पर्वते खलु हृदे सत्यं तत्। तत्र वन्यमान् धूमादिति स्थलं वन्यमान् धूमादिति स्थलम्। इदं पुरोवर्तित्वं वन्यव्याप्यमपि అంటే पक्षः भिन्नभिन्नतया भवद्भिरुक्तः अवश्यं वक्तव्यं वा इति चिन्तितं मया। तत्र पुरोवर्तित्वं यतः स्थलं भिन्नतया न प्रदर्शितं व्याख्याने। पुरोवर्तिपर्वते विरुद्धे च तत्र स्थलं तु व्याख्याने पुरोवर्तित्वे स्थलं प्रदर्श्य पुरोवर्तिपर्वतो वन्यमान् धूमात् इति स्थलं प्रदर्श्य पुरोवर्तित्वे अतिव्याप्तिः। तत्र यदि पुरोवर्तित्वं पर्वतनिष्ठं गृह्यते चेत् व्याप्ये विरुद्धे च अतिव्याप्तिः इति एकैकम् उच्यते चेत् एकैक व्यावृत्तत्वं वा अथवा साहचर्यं वा एकमादाय उच्यते चेत् अनुपादाने कोटिद्वये अनुपादाने इदानीं कोटिद्वयोपस्थितिजनकम् इति पदं नास्ति। केवलं साध्यसन्देहजनकं यत् पठति। तत्र व्याप्ये विरुद्धे च अतिव्याप्तिः कुत्र उक्ता अस्ति? इदानीं पुरोवर्तिपर्वतो वन्यमान् धूमात् स्थलं प्रदर्शितं। व्याप्ये विरुद्धे च इति मूले अस्ति। मूले अस्ति। मूले स्थलं न प्रदर्शितं। मूले तु स्थलं न प्रदर्शितं। व्याख्याने कुत्र इति चेत् पुरोवर्तिपर्वतो वन्यमान् धूमात् स्थलं स्वीकृत्य
पुरोवर्तित्वे व्याप्ये विरुद्धे च इत्युक्तं मया कथं गृहीतं तस्मिन्नेव स्थले भवति इति चिन्तितं मया। पुरोवर्तित्वे अतिव्याप्तिः इत्युक्तौ इदं पुरोवर्तित्वं वह्निव्याप्यमपि भवति वह्निविरुद्धमपि भवति। पर्वतनिष्ठं पुरोवर्तित्वं द्वयं कथं तदेव पर्वतनिष्ठं पुरोवर्तित्वमिति अवश्यं वक्तव्यं वा? पुरोवर्तिपर्वतवन्यमान् धूमादिति स्वामिति स्वीकृतं पर्वतगतं पुरोवर्तित्वमाना एव तत्र विचारः कर्तव्यः। तस्मिन् तु भवति चेत् व्याप्यत्वं भवति। तद् वक्तव्यं वा इति चिन्तितं। पुरोवर्तित्वविशिष्ट पर्वतो वन्यमान् इति स्थलमस्ति। पुरोवर्तित्वविशिष्ट पर्वतो वन्यमान् पुरोवर्तित्वं कश्चन धर्मः, तादृश पुरोवर्तित्ववैशिष्ट्यं पर्वते भाति नाम स्थलं कल्याणमहाशय स्थलं भिन्नभिन्नतया न प्रदर्शितम् इति कृत्वा भवति वा इति मया एकस्मिन्नेव स्थले भवति वा इति चिन्तितम्। अतः अपि च यदि पर्वतनिष्ठं पुरोवर्तित्वं तर्हि व्याप्ये, हृदनिष्ठं पुरोवर्तित्वं चेत् विरुद्धे इति किमर्थं वक्तव्यम् इति स्थलं भिन्नं भिन्नं भवति चेत् पर्वतनिष्ठं पुरोवर्तित्वमेकमिति हृदनिष्ठं पुरोवर्तित्वमेव न अतिव्याप्तिस्तु पुरोवर्तित्वेव आश्रयभेदेन तत्र तस्य व्याप्यत्वम् अथवा विरुद्धत्वम् उपात्तं प्रत्यक्षः। अतिव्याप्तिकथनं पुरोवर्तित्वेव पुरोवर्तित्वं किन्निष्ठं वह्निः इति परित्यज्य पुरोवर्तिः वह्निमान् पर्वतः इति परित्यज्य पुरोवर्तिः वह्निमान् धूमाः इति ग्रहणे पुरोवर्तिः धृतः इति ग्रहीतुं शक्यते। ज्ञानम् आवश्यकं, दर्मितावच्छेदकप्रकारज्ञानम् आवश्यकं। तत् न भवति। पुरोवर्तिपर्वतो वन्यमान् इति स्थलम् उक्तं, पुरोवर्तिपर्वतो वन्यमान् इति स्थलं स्वीकृतं, तस्मिन्नेव स्थले वक्तुं शक्यते वा इति कथञ्चित् आलोचितं। तत्र इदमेव इति मयापि निर्णयो न कृतः, एवं भवति वा इति। यतः पर्वतनिष्ठं पुरोवर्तित्वं चेत् वह्निव्याप्यं, हृदनिष्ठं पुरोवर्तित्वं चेत् वह्निविरुद्धम्, उभयमपि लक्ष्यमेव इति व्याप्तिः भवति। तर्हि पुरोवर्तिपर्वतो वन्यमान् इति किमर्थं स्वीकृतम् इत्युक्तौ धर्मितावच्छेदकप्रकारज्ञानम् इदम् अवश्यं वक्तव्यम् इति कृत्वा तत् निर्दिष्टम् एकवारं भवन्तः आलोचयन्तु। इदं स्थलं भिन्नभिन्नतया वक्तव्यं वा इति व्याख्याने तु तत् किमपि नोक्तम्। किम विवृत्तिमनोरमटीकायां प्रसिद्धा तत्र तु विवृत्तिटीकायां द्वयमेव प्राक्तुं व्याप्यत्वविरुद्धत्व उपादानाय द्वयमेव सर्वत्र एकैकपदानुपादाने तत्र साहचर्यमात्रोक्तौ अथवा एकैकव्यावृत्तत्वमात्रोक्तौ व्याप्ये वृद्धे इत्यो उच्यते। अवश्यं चेत् तदेव करणीयं। तर्हि तदानीं विरुद्धे इत्युक्तौ तदानीं तु क्लेशः नास्ति। तदा किं पर्वतनिष्ठपुरोवर्तितान् पर्वतो वन्यमान्, पुरोवर्तिपर्वतो वन्यमान्, पुरोवर्तिहृदो वन्यमान् इति स्थलद्वयं स्वीकृते चेत् क्लेशः एव नास्ति। अलक्ष्यत्वं तु अस्ति एव, व्याप्यत्वम् एकं विरुद्धं च अपरं लक्ष्यमेव, क्लेशः एव नास्ति। भवतु तत् किञ्चित् आलोच्यते भवतु। इदानीं कोटिद्वयोपस्थापके पदानुपादाने किं लक्षणं भवति? साध्यसन्देहजनकपक्षधर्मताज्ञानविषयत्वम् इति पुरोवर्तिपर्वतो वन्यमान् धूमादि चत्र पुरोवर्तित्वे व्याप्ये अतिव्याप्ति अथवा विरुद्धे वा अतिव्याप्ति उभयमपि अलक्ष्यमिति कृत्वा तत्र अतिव्याप्तिः। तत्र साध्यसन्देहः इत्युक्तौ पुरोवर्तिपर्वतो वन्यमान् न वा इत्याकारकः साध्यसंशयः। तज्जनकं पक्षधर्मताज्ञानम् इत्युक्तौ पुरोवर्तितावान् पर्वतः। यतः पुरोवर्तितावान् पर्वतः इत्यत्र धर्मितावच्छेदकं पुरोवर्तित्वं, तत्र संशये धर्मितावच्छेदकतया धर्मितावच्छेदकप्रकारकज्ञानम् आवश्यकम्। इदं धर्मितावच्छेदकप्रकारकज्ञानं जातम् इति कृत्वा साध्यसंशयजनकं धर्मितावच्छेदकप्रकारकज्ञानं क्रिया इदं साध्यसंशयजनकं जातम् इति कृत्वा तद्विषयत्वमादाय पुरोवर्तित्वे अतिव्याप्तिः।
विषय पुरोवर्तित्वातिव्याप्तिः व्याप्ये अलक्ष्ये अतिव्याप्तिः अतस्तद्वारणाय कोटिद्वयोपस्थापकत्वं धनं विष्णु इदं ज्ञानं पुरोवर्तितावान् पर्वतः इति ज्ञानं कोटिद्वयोपस्थापकं नास्ति इति कृत्वा कोटिद्वयोपस्थापकत्वाभावात् तज्ज्ञानं स्वीकर्तुं नैव शक्यते इत्युक्त्वा अतिव्याप्तिः नास्ति किञ्चित् अग्रे किञ्चिदुच्यते तत्र तत्र चिन्तामणिकाराणां लक्षणं कथमस्ति साध्यसन्देहजनक कोटिद्वयोपस्थापक पक्षधर्मताज्ञानविषयत्वे सति एकस्मिन् पक्षधर्मताज्ञाने साध्यसन्देहजनकत्वं कोटिद्वयोपस्थापकत्वं च लभ्यते ग्रन्थेन एकदेशे उपस्थितौ कोटिद्वयोपस्थापके इत्यस्य कोटिद्वयोपस्थितजनके इत्यर्थः एकदेशे कोटिद्वयोपस्थितौ साध्यसन्देहजनकत्वं नैव लभ्यते अतः दीधितिकारैः किम् उक्तं साध्यसन्देहजनककोटिद्वयोपस्थापकम् इत्यस्य व्युत्क्रमेण कोटिद्वयोपस्थापकं सत् साध्यसन्देहजनकम् इति व्याख्यानं कोऽर्थः किं कोटिद्वयोपस्थापकं नाम कोटिद्वयोपस्थितिजनकतावान् कोटिद्वयोपस्थितिजनकतावान् साध्यसन्देहजनकं साध्यसन्देहजननवान् कोटिद्वयोपस्थितिजनकतावान् संशयजननवान् इत्यर्थः आगच्छति एवञ्च किम् आगते जननं विधेयं साध्यसन्देहजनन उद्देशतावच्छेदकत्वं कोटिद्वयोपस्थितिजनकतायाम् आगच्छति कोटिद्वयोपस्थितिजनकतायाम् आगच्छति असति बाधके उद्देशतावच्छेदकविधेययोः प्रयोज्यप्रयोजकभावेन नयः औत्सर्गे धनवान् सुखी इत्यत्र धनवन्तम् उद्दिश्य सुखं विधीयते तत्र सुखं विधेयं सुखरूप विधेय उद्देश्यं धनवान् किल उद्देश्यता विधेयोद्देश्यतावच्छेदकता धने अस्ति तत् प्रयोजकत्वं विधेयं सुखं विधेय प्रयोजकत्वं धने आगच्छति एवञ्च किमागतं साध्यसन्देहजनकतायां साध्यसंशयजनकतायां कोटिद्वयोपस्थितिजनकतायां साध्यसन्देहोत्पत्त्यवच्छेदकत्वलाभात् जनन प्रयोजकत्वलाभात् साध्यसन्देहोत्पत्ति प्रयोजकत्वलाभात् किं कोटिद्वयोपस्थितेः द्वारतालाभः कोटिद्वयोपस्थितेः द्वारतालाभः नाम कोटिद्वयोपस्थितिं द्वारीकृत्य साध्यसन्देहजनकं पक्षधर्मता ज्ञानम् साध्यसन्देहजनकं पक्षधर्मताज्ञानम् इति आगतं साध्यसन्देहजनिका कोटिद्वयोपस्थितिः कुत्र आगतं तदा इतोपि साक्षादागच्छति किञ्चित् आलोच्यते चेत् व्याख्यानेऽपि अस्ति तत्र चक्षुस्संयोगजनकं चक्षुः फलस्य चाक्षुषस्यापि जनकं चक्षुस्संयोगजनकं चक्षुः फलस्य चाक्षुषस्य जनकम् एवमेव कोटिद्वयोपस्थितिजनकं पक्षधर्मताज्ञानं किं साध्यसंशयजनकम् इत्यागतं फलस्य साध्यसंशयजनकम् इति इदानीमपि कोटिद्वयोपस्थितौ साध्यसंशयजनकत्वं कथम् आगतम् इत्युक्तौ तत्रापि कश्चन विशेषः व्यापारत्वं कस्य कोटिद्वयोपस्थितेः व्यापारत्वं नाम
तज्जन्यत्वे तज्जन्यजनकत्वम् इदानीं पक्षधर्मताज्ञानजन्यत्वे सति पक्षधर्मताज्ञानजन्यसंशयजनकत्वम् इत्यागतम् यदा व्यापारत्वं वर्णनीयं चेत् कोटिद्वयोपस्थितौ व्यापारत्वं वर्णनीयं चेत् तज्जन्यत्वे तज्जन्यजनकत्वं वर्णनीयम् एवञ्च इदानीं किम् आगतं पक्षधर्मताज्ञानजन्यत्वम् आगतं पक्षधर्मताज्ञानजन्य संशयजनकत्वम् आगतम् एवञ्च पक्षधर्मताज्ञानजन्यत्वं संशये पक्षधर्मताज्ञानजन्य संशयजनकत्वम् उपस्थितो आगतम् एवं स संशयजनक उपस्थितिः इति अर्थात् आगतमेव किल एवञ्च अनेन दिधिग्रन्थेन कोटिद्वयोपस्थापकं सत् पक्षधर्मताज्ञानं साध्यसन्देहजनक कोटिद्वयोपस्थितिजनकम् इति यावत् इति ग्रन्थेन गदाधरभट्टाचार्यैः एवं व्याख्यानं साध्यसन्देहजनक कोटिद्वयोपस्थितिजनक पक्षधर्मताज्ञान विषयत्वम् इति व्याख्यानं कृतम् एवञ्च त्रिष्वपि सव्यभिचारेषु लक्षणसमन्वयः भवति इति कृत्वा इदं लक्षणं निर्दुष्टं नाम इदानीम् अस्याम् अवस्थायाम् इदं लक्षणं निर्दुष्टम् इति कृत्वा अत्र मया क्रियते सर्वेषां प्रणामः इदानीं